द्वादश स्कन्धः अथ द्वादशोऽध्यायः। सूत उवाच नमो धर्माय महते नमः कृष्णाय वेधसे ब्राह्मणेभ्यो नमस्कृत्य धर्मान् वक्ष्ये सनातनान् एतद्वकथितं विप्रा विष्णोः चरितमद्भुतं भवद्भयदहं पृष्टो नराणां पुरुषोचितम् अत्र संकीर्तितः साक्षात् सर्वपापहरो हरिः नारायणो ऋषिकेशो भगवान् सात्वतापतिः अत्र ब्रह्म परं गुह्यं जगदप्रभवाप्ययं ज्ञानं चेदुपाख्यानं प्रोक्तं विज्ञानसंयुतं भक्तियोगसमाख्यातो वैराग्यं च तदाश्रयम् पारीक्षितमुपाख्यानं नारदाख्यानमेव च प्रायोपवेशो राजर्षेः विप्रशापात् परीक्षितः शुकस्य ब्रह्मर्षमस्य संवादश्च परीक्षितः योगधारणयोत्क्रान्तिः संवादो नारदाचयोः अवतारानुगीतं च सर्गप्राधानिको व्रतः विदुरोद्धव संवादः क्षत्रिमैत्रेययोस्ततः पुराण संहिता पृष्ठो महापुरुष संस्थितिः अतः प्राकृतिकः सर्गः सप्त वैकृतिकाश्च ये ततो ब्रह्माण्ड सम्भूतिः वैराजः पुरुषो यतः कालस्य स्थूल सूक्ष्मस्य गतिपद्मसमुद्भवः भुव उद्धरणे अम्भोदेये हिरण्याक्षवदो यथा ऊर्ध्वतिव्यगवाक् सर्गो रुद्रसर्गस्तथैव च अर्धनारीनरस्यादय यतस्वायं भुवो मनुः शतरूपा च या स्त्रीणाम् आद्या प्रकृतिरुत्तमा सन्तानो धर्मपत्नीनां कर्दमस्य प्रजापतेः अवतारो भगवतः कपिलस्य महात्मनः देवहूत्यास्य संवादः कपिलेन च धीमता नवब्रह्म समुत्पत्तिः दक्षयज्ञ विनाशनं ध्रुवस्य चरितं पश्चात् पृथो प्राचीन बर्हिषः नारदस्य च संवादः ततः प्रियव्रतं द्विजाः नाभीस्ततोऽनुचरितं ऋषभस्य भरतस्य च द्वीपवर्ष समुद्राणां गिरिनद्युपवर्णनं ज्योतिश्चक्रस्य संस्थानं पाताल नरकस्थितिः दक्षजन्म प्रचेतोभ्यः तत्पुत्रीणां च सन्ततिः यतो देवासुरनराः तिर्यन्नखगादयः स्वाष्टस्य जन्मनिधनं पुत्रयोश्च दिदेद्विजाः दैत्येश्वरस्य चरितं प्रह्लादस्य महात्मनः मन्वन्तरानुकथनं गजेन्द्रस्य विमोक्षणं मन्वन्तरावताराश्च विष्णोर्हयशिरादयः कौर्मं दान्वन्तरं मात्स्यं वामनं च जगत्पतेः क्षीरोदमदनं तत्त्वज अमृतार्ते दिवौकसा देवासुरमहायुद्धं राजवंशानुकीर्तनं इक्ष्वाकुजन्म तद्वंशः सुद्युम्नस्य महात्मनः इलोपाख्यानमत्रोक्तं तारोपाख्यानमेव च सूर्यवंशानुकथनं शशादाध्यानृगादयः सौकन्यं चातशर्यातेगे ककुस्तस्य च धीमतः खट्वाङ्गस्य च मान्धातुः सौभरे सगरस्य च रामस्य कौसलेन्द्रस्य चरितं किल्बिषावहं निमेरङ्गपरित्यागो जनकानां च सम्भवः रामश्च भार्गवेन्द्रस्य निक्षत्रकरणं भुवः ऐरस्य सोमवंशस्य ययातेर्नकुशस्य च दौष्यन्तेर्भरतस्यापि शन्तनोत्सुतस्य च ययातेर्ज्येष्ठपुत्रस्य यदोर्वंशोऽनुकीर्तितः यत्रावतीर्णो भगवान् कृष्णाख्यो जगदीश्वरः वसुदेव गृहे जन्म ततो वृद्धिश्च गोकुले
तस्य कर्माण्यपाराणि कीर्तितानि असुरद्विषः पूतनासुपयः पानं शकटोच्चाटनं शिशोः तृणावर्तस्य निष्पेषः तथैव भगवत्सयोः धेनुकस्य सह भ्रातुः प्रलम्बस्य संशयः गोपानां च परित्राणं दावाग्रे परिसर्पदः गमनं कालियस्याहेगे अहार्हे नन्दमोक्षणं व्रतचर्या तु कन्यानाय यत्र तुष्टोच्युतो व्रतैः प्रसादो यज्ञपत्नीभ्यो विप्राणां चानुतापनं गोवर्धनोद्धारणं च शक्रस्य सुरभेरथ यज्ञाभिषेकं कृष्णस्य श्रीक्रीडा च रात्रिषु शङ्खचूडस्य दुर्बुद्धेः वधोरिष्टस्य केशिनः अक्रूरागमनं पश्चात् प्रस्थानं रामकृष्णयोः प्रजस्त्रीणां विलापश्च मथुरालोकनं ततः गजमुष्टिकचाणूर कंसादीनां च यो वदः मृतस्यानयनं सूनो पुनः सान्दीपनेर्गुरोः मथुरायामिव सदा यदुचक्रस्य यत्प्रियं कृतमुद्धव रामाभ्यां युतेन हरिणा द्विजाः जरासन्धसमानीतः सैन्यस्य बहुशो वधः घातनं यवनेन्द्रस्य कुशस्थल्यानिवेशनम् आदानं पारिजातस्य सुधर्माया सुरालयात् रुक्मिण्या हरणं युद्धे प्रमथ्यद्विषतो हरेः हरस्य जृम्भणं युद्धे बाणस्य भुजकृन्तनं राज्योतिशपतिं हत्वा कन्यानाभरणं च यत् चैत्यपौण्ड्रकशालानां दन्तवक्त्रस्य दुर्मतेः शम्बरो द्विविधः पीठो पुरः पञ्चजनादयः आहात्यं च वदस्तेषां वाराणस्याष्टदाहनम् भारावतरणं भूमेः निमित्तीकृत्य पाण्डवान् विप्रशापापदेशेन संहारस्वकुलस्य च उद्धवस्य च संवादो वासुदेवस्य चाद्भुतः यत्राप्तविद्याय किल प्रोक्ता धर्मविनिर्णयः ततो मत्यपरित्याग आत्मयोगानुभावतः युगलक्षणवृत्तिश्च कलौ नृणां पप्लवः चतुर्विधश्च प्रलय उत्पत्तिस्त्रिविधा तथा देहत्यागश्च राजर्षे विष्णुरापस्य धीमतः शाखाप्रणयनं ऋषेः मार्कण्डेयस्य सत्कथा महापुरुषविन्यासः सूर्यस्य जगदात्परः इति चोक्तं द्विजश्रेष्ठः यत्पृष्टोऽहं निहास्मिवः लीलावतारकर्णाण्ये कीर्तितानीह सर्वशः पतितस्खलितश्चार्तः श्रुत्वा वा विवशो भुवन् हरये नम इत्युच्चैः मुच्यते सर्वपातकात् पतितस्खलितश्चार्तः श्रुत्वा वा विवशो ब्रुवन् हरये नम इत्युच्चैः मुच्यते सर्वपातकात् संकीर्त्यमानो भगवान् अनन्तः श्रुतानुभावो व्यसनं पुंसां प्रविश्य चित्तं विदुनोत्यशेषं यथा तमूर्खो भ्रमिताः सतीरसत्कथा न कथ्यते यद्भगवान् दोक्षिणः तदेव सत्यं तदुहैव मङ्गलं तदेव पुण्यं भगवद्गुणोदयं तदेव रम्यं रुचिरं नवं नवम् तदेव शश्वन्मनसो महोत्सवं तदेव शोकार्णव शोषणं नृणाम् यदुत्तम श्लोक यशोनुगीयते नत्वचित्रपदं हरे यशो जगत्पवित्रं गृह्णीत कर्हिचित् तद्वांशतीर्थं न तु हंस सेवितं यत्राचितस्तत्र हि साधवो मलाः सवाग्विसर्गो जनदाः संप्लवो यस्मिन् प्रतिश्लोकमवद्धवत्यपि रामान्यनन्तस्य यशोङ्गितानि यत् शृण्वन्ति गायन्ति गृह्णन्ति साधवः नैष्कर्म्यमप्यच्युत भाववर्जितं
न शोभते ज्ञानमलं निरञ्जनं कुतः पुनः षष्पदभद्रमीश्वरे न ह्यर्पितं कर्म यदप्यनुत्तमं यशस्त्रियामेव परिश्रमः परो वर्णाश्रमाचार तपस्सुतादिषु अविस्मृति श्रीधरपादपद्मयोः गुणानुवाद श्रवणादिभिर्हरेः अविस्मृति कृष्णपदारविन्दयोः चिनोत्य भद्राणि शमं तनोति च सत्त्वस्य शुद्धिं परमात्मभक्तिं ज्ञानं च विज्ञानविरागयुक्तं यूयं द्विजाग्र्यावत भूरिभागा यश्वश्चदात्मन्यखिलात्मभूतं नारायणं देवमदेवमीशम् अजस्रभावावदता विवेश्य अहं च संस्मारित आत्मतत्त्वं श्रुतं पुरा मे परमर्षि वक्त्रात् प्रायोपवेशे नृपते परीक्षितः तदसृषीणां महतां शशृङ्गताम् एतत्कथितं विप्राः कथनीयोर्कर्मणः माहात्म्यं वासुदेवस्य सर्वाशुभविनाशनम् य एवं श्रावये नित्यं याम् अक्षणं मनन्यधीः श्रद्धावान् यो अनुशृणुयात् गुणात्यात्मानमेव सः द्वादश्यामेकादश्या वा शृण्वन् आयुष्यवान् भवेत् पठत्यनष्टं प्रयतः ततो भवत्यपातकी पुष्करे मथुरायां च द्वारवत्यां यदा त्ववान् उपोष्य संहितानेका पठित्वा मुच्यते भयात् देवतामुनयः सिद्धाः पितरो मनवोर्पाः यच्छन्ति कामान् गृणतः शृण्वतो यस्य कीर्तनात् ऋचो यजूंषि सामानि द्विजोदीत्यानुविन्दते मधुकुल्या घृतकुल्याः पयकुल्याश्च तत्फलं पुराणसंहितामेता अधीत्य प्रयतो द्विजः प्रोक्तं भगवता यत्तु तत्पदं परमं व्रजेत् विप्रोदीत्याप्नुयात् प्रज्ञां प्राधान्यो यदि मेखलायां वैश्यो निधिपतित्वं च शूद्रशुद्धेत पातकात् कलिमल संहृत कालनोऽखिलेशो हरिरतरत्र न गीयते यतीक्ष्णम् इह तु पुनर्भगवान् अशेषमूर्तिः परिपठितोऽनुपदं कथा प्रसङ्गैः तमहमजमनन्तमात्मतत्त्वं जगदुदयस्थिति संयमात्मशक्तिं द्युपतिभिरजशक्रशङ्कराद्यैः दुरवसितं स्तवम् अच्युतं नतोऽस्मि उपचित नवशक्तिभिः स्व आत्मनि उपरिचित स्थिरजङ्गमालयाय भगवत उपलब्धिमात्रदायाम्ये सुरऋषभाय नमः सनातनाय स्वसुखनिवृतचेताः तत्पुतस्तान्यभावोऽपि अजितरुचिरलीलाया कृष्णसारस्तरीयम् यदनुत कृपया यहाय तत्त्वदीपं पुराणम् तमखिल वृजिनग्नौ व्याससूनुं नतोऽस्मि इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां द्वादशस्कन्धार्धिनिरूपणं नाम द्वादशोऽध्यायः। श्रीहरये नमः, श्रीहरये नमः, श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्द गोविन्द। प्रेमिकेन्द्र सद्गुरुनाथ महाराज की जय।